चोत्रं त्रिनेत्रं एतद्ध्याने स्वपुष्पविलुत्राणि समर्पयामि शाम्ब सदाशिवाय वैद्यनाथाय ओम नमः शिवाय नमः ओम नमः शिवाय नमः। ह्योम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपादो स भूमिकुं सर्वतस्मिदाजयषदशाङ्गुलं पुरुष एवेदकुं सर्वं च भूतं च भाव्यम् उतामृततशेषानो जदन्नेन तिरोहति तावानस्य महिमातो जायांश्च पुरुषः पादोश्च विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयपुरुषः पादोषेह भवत् पुनः ततो विश्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमथो पुरः तस्मात् सर्वभूतः संहृतं त्रिखदाजम् वसुंसाश्चक्रे वायव्यानारण्या ग्राम्याश्च चे तस्मात् सर्वभूतरिचः सामानि च गिरे छन्दाकुशि च गिरे तस्मात् जायत